ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पद आनशृण्वन्नोतिभिः सीदसादनम् ॐ श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्र्यवतु। श्रीमहासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ नमो भगवते रुद्राय आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्ताय दुःखक्षयकरो भव। असाध्यसाधकस्वामिन् असाध्यं तव किं वद। रामदूतकृपां सिन्धो मत्कार्यं साधय प्रभो। अथ सप्तत्रिंशः सर्गः। सीता तद्वचनं श्रुत्वा पूर्णचन्द्रनिभाननां हनुमन्तमुवाचेदं धर्मार्धसहितं वचः। सीता तद्वचनं श्रुत्वा पूर्णचन्द्रनिभाननां हनुमन्तमुवाचेदं धर्मार्थसहितं वचः। अमृतं विशसं सृष्टं त्वया वानरभाषितं यच्च नान्यमना रामो यच्च शोकपरायणः। ऐश्वर्ये वा सुविस्तीर्णे व्यसने वा सुदारुणे रज्ज्वेव पुरुषं बद्ध्वा कृतान्तः परिकर्षति। विदीर्णो नमसंहार्य प्राणिनां प्लवगोत्तमा सौमित्रिं माञ्च रामं च व्यसनैः पश्य मोहितान्। शोकस्यास्य कदा पारं राघवोऽधिगमिष्यति। प्लवमानः परिश्रान्तो हतनौ सागरे यथा राक्षसानां वधं कृत्वा सूदयित्वा च रावणं लङ्कामुन्मूलितां कृत्वा कदा द्रक्ष्यति मां पतिः। स वाच्यः सन्त्वरस्येषि यावदेव न पूर्यते। अयं संवत्सरः कालस्तावद्धि मम जीवितम्। वर्तते दशमो मासौ द्वौ तु शेषौ प्लवङ्गमा रावणेन नृशंसेन समयो यः कृतो मम। विभीषणेन च भ्रात्रा मम निर्यातनं प्रति अनुनीतप्रयत्नेन न च तत्कुरुते मतिं। मम प्रतिप्रदानं हि रावणस्य न रोचते। रावणं मार्गते शङ्के मृत्युः कालवशङ्गतं। ज्येष्ठा कन्या नला नाम विभीषणसुता कपे तया ममेदमाख्यातं मात्रा प्रहितया स्वयम् असंशेयं हरिश्रेष्ठ क्षिप्रं मां प्राप्स्यते पतिः। अन्तरात्मा हि मे शुद्धस्तस्मिंश्च बहवो गुणाः उत्साहः पौरुषं सत्त्वमानुशंस्यं सुतज्ञतां विक्रमश्च प्रभावश्च सन्ति वानरराघवे। चतुर्दशसहस्राणि राक्षसानां जगानयः जनस्थाने विना भ्रात्रा शत्रुः कस्तस्य नो द्विजेतु। न स शक्यस्तुलयितुं व्यसनैः पुरुषर्षभः। अहं तस्य प्रभावज्ञा शुक्रस्येव पुलोमजा शरजालां सुमाञ्चारां शलजालां सुमाञ्चोरः कपेरामदिवाकरः। शत्रुरक्षोमयन्तोऽयमुपशोषन् नयिष्यति इति सञ्जल्पमानां तां रामार्धे शोककर्षिताम्। अश्रुसम्पूर्णनयनामुवाच वचनं कपिः श्रुत्वैव तु वचो मह्यं क्षिप्रमेष्यति राघवः। शमों प्रकर्षन् महतीं हर्युक्षगणसङ्कुलाम्
अथवा मोचयिष्यामि त्वामद्वैव वरानने अस्माद्दुःखादुपारोह मम पृष्ठमनिन्दिते त्वां तु पृष्ठगतां कृत्वा सन्तरिष्यामि सागरम् शक्तिरस्ति हि मे वोढुं लङ्कामपि सरावणाम् अहं प्रस्रवणस्ताय राघवायाद्य मैथिलीं प्रापयिष्यामि चक्राय हव्यं हुतमिवानलः द्रक्ष्यस्यद्यैव वैदेहि राघवं सह लक्ष्मणम् व्यवसाय समायुक्तं विष्णुं दैत्यवदे यथा त्वद्दर्शनकृतोत्साहमाश्रमस्तं महाबलं पुरन्दरमिवासीनं नाकराजस्य मूर्धनीं पृष्ठमारोह मे देवि मा विकाङ्क्षस्व शोभनीं योगमन्विच्चरामेण शशाङ्केनेव रोहिणीं कदयन्तीव चन्द्रेण सूर्येण च महर्षिषां मत्पृष्ठमधिरुह्यत्वं तराकाशमहार्णवौ न हि मे सम्प्रयातस्य त्वामितो नयतोऽङ्गणीम् अनुगन्तुं गतिं शक्ताः सर्वे लङ्कानिवासिनः यदैवाहमिह प्राप्तस्तदैवाहमसंशयम् यास्यामि पश्य वैदेहि त्वामुद्यम्य विहायसम् मैथिली तु हरिश्रेष्ठा श्रुत्वा वचनमद्भुतम् हर्षविस्मितसर्वाङ्गी हनुमन्तमदाब्रवीतु हनुमन्दोरमध्वानं कथं मां वोढुमिच्छसि तदेव खलु ते मन्ये कपित्वं हरियूधप कथं वाल्पशरीरस्त्वं मामितो नेतुमिच्छसि सकाशं मानवेन्द्रस्य भर्तुर्मे प्लवगर्षभा सीताया वचनं श्रुत्वा हनुमान् मारुतात्मजः चिन्तयामास लक्ष्मीवान्नवं परिभवं कृतं न मे जानाति सत्वं वा प्रभावं वासिते क्षणां तस्मात् पश्यतु वैदेही यद्रूपं मम कामतः इति संचिन्त्य हनुमांस्तदा प्लवगसत्तमः दर्शयामास वैदेह्या स्वरूपमरिमर्दनः स तस्मात् पादपाद्धीमानाप्लुत्य प्लवगर्षभः ततो वर्धितुमारेभे सीता प्रत्ययकारणात् मेरुमन्धरसङ्कासो बभौ दीप्तानलप्रभः अग्रतो व्यवतस्तेष सीताया वानरोत्तमः हरिपर्वतसङ्कासस्ताम्रवक्त्रो महाबलः वज्रदंष्ट्रनको भीमो वैदेहीमिदमब्रवीतु सपर्वतमनोद्देशां साट्टप्राकारतोरणां लङ्कामिमां सनादां वा नयितुं शक्तिरस्ति मे तदवस्थाप्यतां बुद्धिरलं देवि विकाङ्क्षया विशोकं कुरु वैदेहि राघवं सह लक्ष्मणम् तं दृष्ट्वा चलसङ्काचमुवाच जनकात्मजा पद्मपत्रविशालाक्षी मारुतस्यौ रसं सुतं तव सत्त्वं बलं चैव विजानामि महाकपे वायोरिव गतिं चापि तेजश्चाग्नेरिवाद्भुतं प्राकृतोऽन्यकतं चेमां भूमिमागन्तुमर्हति उददेरप्रमेयस्य पारं वानरपुङ्गवः जानामि गमने शक्तिं नयने चापि ते मम अवश्यं सम्प्रदार्यासु कार्यसिद्धिर्महात्मनः अयुक्तं तु कपिश्रेष्ठ मम गन्तुं त्वया नघ वायुवेगसवेगस्य वेगो मां मोहयेत्तव अहमाकाशमापन्ना ह्युपर्युपरि सागरं प्रपतेयं हि ते पृष्ठाद्वयाद्वेगेन गच्छतः पतिता सागरे चाहं तिमिनक्रजुषाकुले भवेयमासु विवसायां यादसामन्नमुत्तमं न च शक्ये त्वया सार्धं गन्तुं शत्रुविनाशनां कलत्रवति सन्देहस्तव
त्वय्यपि स्याद संशयः क्रियमाणान्तु मां दृष्ट्वा राक्षसा भीमविक्रमाः अनुगच्छेयुरादिष्टा रावणेन दुरात्मना तैस्त्वं परिवृतः शूरैः शूलमुद्गरपाणिभिः भवेस्त्वं संशयं प्राप्तो मया वीरकलत्रवान् सायुधा बहवो व्योम्नि राक्षसास्त्वं निरायुधः कथं शक्ष्यसि संयातुं मां चैव परिरक्षितुं युध्यमानस्य रक्षोभिस्तवैतैः क्रूरकर्मभिः प्रपतेयं हि ते पृष्ठाद्भयाट्टा कपि सत्तमा अदं रक्षांसि भीमानि महान्ति बलवन्ति च कथं कथञ्चित् साम्पराये त्वां कथञ्चित् साम्पराये त्वां जयेयुः कपि सत्तमाम् अथवा युध्यमानस्य पतेयं विमुखस्य ते पतिताञ्च गृहीत्वा मां नयेयुः पापराक्षसाः मां वा हरेयुस्तद्दस्ताद्विशसेयुरथापि वा अव्यवस्थौ हि दृश्यते युद्धे जयपराजयौ अहं वापि विपद्येयं रक्षोभिरभितज्जिता त्वत्प्रयत्नो हरिश्रेष्ठ भवेन्निष्फलयेवितुं कामं त्वमसि पर्याप्तो निहन्तुं सर्वराक्षसान् राघवस्य यशो हि ये त्वया शक्तैस्तु राक्षसैः अदवादाय रक्षांसि न्यसेयुः संवृते हिमम् अदवादाय रक्षांस्यस्न्यसेयुः संवृते हिमां यत्र तेनाभिजानीयुर्हरयो नापि राघवौ आरम्भस्तु मदर्दोऽयं ततस्तव निरर्धकः त्वया हि सह रामस्य महानागमने गुणः मयि जीवितमायत्तम् राघवस्य महात्मनः भ्रातॄणां च महाबाहो तव राजकुलस्य च तौ निराशौ मदर्दन्तु शोकसन्तापकर्षितौ सह त्यक्षत प्राणसंग्रहं भर्तृभक्तिं पुरस्कृत्य रामादन्यस्य वानर न स्पृशामि शरीरं तु पुंसो वानरपुङ्गव यदहङ्गात्तसंस्पर्शं रावणस्य बलाद्गताम् अनीशां किं करिष्यामि विनादा विवशासति यदि रामो दशग्रीवमिह अत्वा सबान्धवम् मामितो गृह्य गच्छेद तत्तस्य सदृशं भवेत् श्रुता हि दृष्टाश्च मया पराक्रमा महात्मनस्तस्य रणावमर्दिनः न देवगन्धर्वभुजङ्गराक्षसा भवन्ति रामेण समाहि संयुगे समीक्षतं सयति चित्रकार्मुकं महाबलं वासवतुल्यविक्रमं सलक्ष्मणं को विषहेत राघवं हुतासनं दीप्तमिवानिलेरितम् सलक्ष्मणं राघवमाजिमर्दनं दिशा गजं मत्तमिव व्यवस्थितं सहेतको वानरमुख्यसंयुगे युगान्तसूर्यप्रतिमं शरार्चिषं समे हरिश्रेष्ठ सलक्ष्मणं पतिं सयूदपं क्षिप्रमियोपपादयां चिराय रामं प्रति शोककर्षितां कुरुष्व मां वानरमुख्यहर्षितां समे हरिश्रेष्ठ सलक्ष्मणं पतिं सयूदपं क्षिप्रमिहोपपादयां चिराय रामं प्रति शोककर्षितां कुरुष्व मां वानरमुख्यहर्षिताम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 37 सर्गः समाप्तः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्।
त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् अनुमन्यत्नमास्ताय दुःखक्षयकरो भव। अध 38 सर्गः। ततः स कपिशार्दूलस्तेन वाक्येन हर्षितः सीतामुवाच तच्छ्रुत्वा वाक्यं वाक्यविशारदः। ततः स कपिशार्दूलस्तेन वाक्येन हर्षितः सीतामुवाच तच्छ्रुत्वा वाक्यं वाक्यविशारदः। युक्तरूपं त्वया देवि भाषितं शुभदर्शने सदृशं श्रीस्वभावस्य स्वाद्वीनां विनयस्य च स्त्रीत्वन्न तु समर्थं हि सागरं व्यतिवर्तितुं मामधिष्ठाय विस्तीर्णं शतयोजनमायतं द्वितीयं कारणं यच्च ब्रवीषि विनयान्विते रामादन्यस्य नार्हामि संस्पर्शमिति जानकी एतत्ते देवि सदृशं प्रज्ञास्तस्य महात्मनः काह्यन्यात्वामृते देवि ब्रूयाद्वचनमीदृशं श्रोष्यते चैव काकुत्सः सर्वं निर्वशेषतः चेष्टितं यत्त्वया देवि भाषितं मम चाग्रतः कारणैर्बहुभिर्देवि रामप्रियचिकीर्षया स्नेहप्रस्कन्नमनसा मयैतत् समुदीरितं लङ्काया दुष्प्रवेशस्वाद्दुस्तरत्वान्महोदधेः सामर्थ्यादात्मनश्चैव मयैतत् सुमुदीरितम् इच्छामि त्वां समानेतुमद्वैव रघुबन्धुना गुरुस्नेहेन भक्त्या च नान्यतैतदुदाहृतं यदि नो सहसेयातुं मया सार्धमनिन्दिते अभिज्ञानं प्रयच्छत्वं जानीयाद् राघवो हि यत् एवमुक्ता हनुमता सीता सुरसुतोपमाम् उवाच वचनं मन्दं बाष्पप्रग्रदिताक्षरम् इदं श्रेष्ठमविज्ञानं ब्रूयास्त्वं तु मम प्रियं शैलस्य चित्रकूटस्य पादे पूर्वोत्तरे पुरा तापसाश्रमवासिन्याः प्राज्यमूलफलोदके तस्मिन् सिद्धाश्रमे देशे मन्दाकिन्याह्यदूरतः तस्योपवनषण्डेषु नानापुष्पसुगन्धिषु विहृत्य सलिलक्लिन्नातवाङ्के समुपाविशम् ततो मां स समायुक्तो वायसः पर्युतुण्डयतु तमहं लोष्टमुद्यम्य वानरां वारयामि स्म वायसम् धारयन् स च मां काकस्तत्रैव परिलीयते न चाप्युपारमन् मां साद्भक्षाद्दी बलिभोजनः उत्कर्षन्त्याञ्च रशनां क्रुद्धायां मयि पक्षिणीं स्रस्यमाणे च वसने ततो दृष्टा त्वया ह्यहम् त्वयापहसिता चाहं क्रुद्धा सल्लज्जिता तदा भक्षगृध्नेन काकेन दारिता त्वामुपागता आसीनस्य च ते श्रान्ता पुनरुत्सङ्गमाविशम् क्रुध्यन्ती च प्रहृष्टेन त्वयाहं परिसात्विता बाष्पपूर्णमुखी मन्दं चक्षुषी परिमार्जति लक्षिताहं त्वया नादवायसेन प्रकोपिता परिश्रमा प्रसुप्ता च राघवाङ्केऽप्यहं चिरं पर्यायेन प्रसुप्तश्च ममाङ्के भरताग्रजः स तत्र पुनरेवादवायसः समुपागमतु ततः सुप्तप्रबुद्धां मां राघवाङ्काः समुत्थितां वायसः सहसागम्य विददारस्तनान्तरे पुनरदोः सत्यविददारसमाभृतां विददारसमामृशं ततः समुक्षितो रामो मुक्तैः शोणितबिन्दुभिः वायसेन ततस्तेन बलवत्क्लिश्यमानया
समया बोधितः श्रीमान् सुखसुप्तः परन्तपः समान् दृष्ट्वा महाबाहुर्वितुन्नां स्तनयोस्तदा आशीविषयवक्रुद्धः स्वसन् वाक्यमभाषत केन तेनागनासोर्विक्षतं वैस्तनान्तरं क्रीडति सरोषेण पञ्चवक्त्रेण भोगिना वीक्षमाणस्ततस्तं वै वायसं समुदैक्षत नखैः सरुदिरैस्तीक्ष्णैर्मामेवाभिमुखं स्थितं पुत्रः किल सशक्रस्य वायसः पततां वरः धरान्तरगतः शीघ्रं पवनस्य गतौ समः ततस्तस्मिन्महाबाहुः कोपसंवित्तते क्षणः वायसे कृतवान् क्रूरां मतिं मतिमतां वरः सदर्पं संस्तराद् गृह्य ब्राह्मणास्त्रेण योजयत् सदीप्त इव कालाग्निर्जज्ज्वालाभिमुखो द्विजं सतं प्रदीप्तं चिक्षेप दद्भन्तं वायसं प्रति ततस्तं वायसं दद्भः सोऽम्बरेणुजगामदम् अनुसृप्तक्तदा काको जगाम विविधां गतिं त्राणकाम इमं लोकं सर्वं वै विचचारः सपित्रा च परित्यक्तः सुरैश्च स महर्षिभिः त्रीन् लोकान् सम्परिक्रम्य तमेव शरणं गतः सतन्निपतितं भूमौ शरण्यः शरणागतं वदार्हमपि काकुत्सः कृपया पर्यपालयत् सशर्म लब्ध्वा लोकेषु तमेव शरणं गतः परिद्योनं विषन्नं च सतमायान्तमब्रवीतु मोगं कर्तुं न शक्यन्तु ब्राह्ममस्त्रं तदुच्यतां यनस्तु दक्षिणाक्षित्वच्चर इत्यतो सोऽब्रवीतुम् इत्यदसोऽब्रवीतु ततस्तस्याक्षिकाकस्य हिनस्ति स्म सदक्षिणं दत्त्वा सदक्षिणं नेत्रं प्राणेभ्यः परिरक्षितः स रामाय नमस्कृत्वा राज्ञे दशरथाय च विसृष्टस्तेन वीरेण प्रतिपेदे स्वयालयं मत्कृते काकमात्रे तु ब्रह्मास्त्रं समुदीरितं कस्माद्यो मां हरस्त्वत्तः क्षमसेतं महीपते स कुरुष्व महोत्साहः कृपामयि नरर्षभा त्वया नादवती नादह्यनादा इव दृश्यते आनुशंस्यं परोधस्मस्त्वत्त एव मया श्रुतः जानामि त्वां महावीर्यं महोत्साहं महाबलम् अपारपारमक्षोभ्यं गाम्भीर्यासागरोपमं भर्तारं ससमुद्राया दारण्यावासवोपमम् एवमस्त्रविदां श्रेष्ठः सत्यवान् बलवानपि किमर्धमस्त्रं रक्षस्सु न योजयसि राघवः न नागा नापि गन्धर्वा नासुरा न मरुद्गणाः रामस्य समरे वेगं शक्ता प्रतिसमाधितुं तस्य वीर्यवदः कश्चिद्यद्यस्ति मय सम्भ्रमः किमर्दन्न शरैस्तीक्ष्णैः क्षयन्नयति राक्षसान् भ्रातुरादेशमादाय लक्ष्मणो वा परन्तपः कस्य हेतोर्नमां वीरः परित्राति महाबलः यदि तौ पुरुषौ व्याघ्रौ वाय्यग्निसमतेजसौ सुराणामपि दुर्धर्षौ किमर्धं मामुपेक्षतः ममैव दुष्कृतं किञ्चिन्महदस्ति न संशयः समर्धावपि तौ यन्मान्नावेक्षेते परन्तपौ वैदेह्यावचनं श्रुत्वा करुणं साश्रुभाषितम् अदाब्रवीन्महातेजा हनुमान् मारुतात्मजः त्वच्चोकविमुखो रामो देवि सत्येन मे शपे रामे दुःखाभिपन्ने च लक्ष्मणः परितप्यते कथञ्चिद्भवति दृष्टा न कालपरिशोचितुम् इमं मुहूर्तं दुःखानां द्रक्ष्यस्यन्तमनिन्दिते तौ वौ पुरुषौ व्याघ्रौ राजपुत्रौ महाबलौ
त्वद्दर्शनकृतोत्साहौ लङ्कामस्मीकरिष्यतः हत्वा च समरे क्रूरं रावणं सह बान्धवम् राघवस्त्वां विशालाक्षि नेष्यति स्यां पुरीं प्रति नेक्षति स्वां पुरीं प्रति ब्रूहि यद्राघवो वाच्यो लक्ष्मणश्च महाबलः सुग्रीवो वापि तेजस्वी हरयोऽपि समागतः युत्युक्तवती तस्मिश्च सीता सुरसुतोपमाम् उवाच शोकसन्तप्ता हनुमन्तं प्लवङ्गमम् कौसल्यालोकभर्तारं सुशिवेयं मनुस्विनीं तं ममार्दे सुखं पृच्छ शिरसा चाभिवादयां सजश्च सर्वरत्नानि प्रियायाश्च वराङ्गनाम् ऐश्वर्यं च विशालायां पृथिव्यामपि दुर्लभं पितरं मातरं चैव सम्मान्याभिप्रसाद्य च अनुप्रव्रजितो रामं सुमित्रायेन सुप्रजाः आनुकूल्येन धर्मात्मा त्यक्त्वा सुखमनुत्तमम् अनुगच्छति काकुत्स्थं भ्रातरं पालयन्वने सिंहस्कन्दो महाबाहुर्मनस्वी प्रियदर्शनः पितृवद्वर्तते रामे मातृवन्मां समाचरन् क्रियमाणान् तदा वीरो न तु मां वेदलक्ष्मणः वृद्धोपसेवी लक्ष्मीवान् शक्तो न बहुभाषिता राजपुत्रप्रियश्रेष्ठः सदृशस्वसुसरस्य मे मम प्रियतरो नित्यं भ्राता रामस्य लक्ष्मणः नियुक्तो दुर्यस्यान्तु तामुद्वहति वीर्यवान् यं दृष्ट्वा राघवो नैव वृत्तमार्यमनुस्मरेतुं सममाद्धाय कुशलं वक्तव्यो वचनान्नम मृदुर्नित्यं सुचिर्दक्षः प्रियो रामस्य लक्ष्मणः यदा हि वारश्रेष्ठदुःखक्षयकरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमां राघवस्त्वस्समारम्भान् मयि यत्नपरो भवेत् इदं ब्रूयाश्च मे नादं सूरं रामं पुनः पुनः जीवितं धारयिष्यामि मासं दशरथात्मजाम् ऊर्ध्वं मासा न जीवेयं सत्येनाहं ब्रवीमि ते रावणेनोपरुद्धां मां निकृत्या पापकर्मणां त्रातुमर्हसि वीरत्वं पातालाधिपकौशिकीं ततो वस्त्रगतं मुक्त्वा दिव्यं चूडामणिं शुभम् प्रदेयो राघवायेति सीता हनुमते ददौ प्रतिगुह्या ततो वीरो मणिरत्नमनुत्तमम् अङ्गुल्यायोजयामास नह्यस्य प्राभवद्भुजः मणिरत्नं कपिम्बरः प्रतिगृह्याभिवाद्य च सीतां प्रदक्षिणं कृत्वा प्रणतः पार्श्वतस्थितः हर्षेण महता युक्तः सीतादर्शनजेन सह हृदयेन गतो रामं शरीरेण तु निष्ठितः मणिवरमुपगृह्यतं महार्हां जनकनुत्पात्नजयादृतं प्रभावात् गिरिरिव पवनावधूतमुक्तः सुखितमना प्रतिसङ्क्रमं प्रपेदे मणिवरमुपगृह्यतं महार्हं जनकनृपात्मजयादृतं प्रभावात् गिरिरिव पवनापधूतमुक्तः सुखितमना प्रतिसङ्क्रमं प्रपेदे इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 38 सर्गः समाप्तः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमां हनुमन्यत्नमास्ताय दुःखक्षयकरो भव। अध 39 सर्गः। मणिं दत्त्वा ततः सीता हनुमन्तमदाब्रवीतुम् अभिज्ञानमभिज्ञातमेतद्रामस्य तत्त्वतः। मणिं दत्त्वा ततः सीता हनुमन्तमदाब्रवीतुम् अभिज्ञानमभिज्ञातमेतद्रामस्य तत्त्वतः। मणिं तु दृष्ट्वा रामो वै त्रयाणां संस्मरिष्यति वीरो जनन्या मम च राज्ञो दशरथस्य च स
त्वं समोत्साहे शोधितो हरिसत्तमाम् अस्मिन् कार्यसमारम्भे प्रचिन्तय यदुत्तरं त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् अनुमन्यत्नमास्ताय दुःखक्षयकरो भवाम् तस्य चिन्तयतो यत्नो दुःखक्षयकरो भवेत् सततेति प्रयज्ञाय मारुतिर्भीमविक्रमः शिरसा वन्द्य वैदेहीं गमनायोपचक्रमे ज्ञात्वा सम्प्रस्थितं देवी वानरं मारुतात्मजं बाष्पगद्गदया वाचा मैथिली वाक्यमब्रवीत् कुशलं हनुमन् ब्रूयाः सहितौ रामलक्ष्मणौ सुग्रीवं च सहामात्यं वृद्धान् सर्वांश वानरान् ब्रूयास्त्वं वानरश्रेष्ठकुशलं धर्मसंहितं यदा स च महाबाहुर्मां तारयति राघवः अस्माद्दुःखामुसंरोधात् त्वं समादातुमर्हसि जीवन्तीं मां यदा रामः सम्भावयति कीर्तिमां तत्तदा हनुमन्वाच्यो वाचा धर्ममवाप्नुहि नित्यमुत्साहयुक्ताश्च वाच श्रुत्वा त्वयेरिताहं वर्ध्यस्यते दाशरथेः पौरुषं मदवाप्तये मत्सन्देशयुता वाच त्वत्तः श्रुत्वैव राघवः पराक्रमविधिं वीरो विधिवत् संविधास्यति सीताया वचनं श्रुत्वा हनुमान् मारुतात्मजः शिरस्यञ्जलिमादाय वाक्यमुत्तरमब्रवीत् क्षिप्रमेष्यति काकुत्सो हर्युर्क्षप्रवरैर्हृतः यस्ते युधि विदित्यारीन् शोकं व्यपनयिष्यति न हि पश्यामि मर्त्येषु नासुरेषु शिरेषु वा यत्तस्य क्षपतो बाणास्तातुमुत्सहते घृतः अप्यर्कमपि सपर्जन्यमपि वैवस्वतं यमं न हि सोढुं रणे शक्तस्तव हेतोर्विशेषतः स हि सागरपर्यन्तां महींशाश्वितुमीहते त्वन्निमित्तो हि रामस्य जयो जनकनन्दिनीं तस्य तद्वचनं श्रुत्वा सम्यक् सत्यं सुभाषितं जानकी बहुमेनेदवचनं चेदमब्रवीत् ततस्त्वं प्रस्थितं सीता वीक्षमाणा पुनः पुनः भर्तृस्नेहान्वितं वाक्यं सौहार्दादनुमानयत् यदि वा मन्यसे वीरवसैकाहमरिन्दमाम् कस्मिंश्चित् संवृते देशे विश्रान्तस्वो गमिष्यसि मम चेदल्पभाग्यायाः सान्निध्यात् तव वानराम् अस्य शोकस्य महतो मुहूर्तं मोक्षणं भवेत् गते हि हरिशार्दूल पुनरागमनाय तु प्राणानामपि सन्देहो मम स्यान्नात्र संशयः दर्शनजस्सोको भूयो मां परितापयेत् दुःखपरामृष्टान् दीपयन्निव वानराम् अयं च वीरसन्देहस्तिष्ठतीव ममाग्रतः सुमहां त्वत्सहायेषु हरिवृक्षेषु हरीश्वर कदन्नु कलदुष्पारं तरिष्यन्ति ममो महोदधिं तानि हर्युक्सैन्यानि तौ वानरवरात्मजौ त्रयाणामेव भूतानां सागरस्यास्य लङ्घने शक्तिः स्याद्वैनते यस्य तव वा मारुतस्य वा तदस्मिन् कार्यनिर्योगे वीरैवं दुरितक्रमे किं पश्यति समाधानं त्वं हि कार्यविदाम्बरः काममस्य त्वमेवैकः कार्यस्य परिसाधने पर्याप्तपरवीरग्नयस्यस्ते फलोदयः बलैः समग्रैर्यदि मां रावणं जित्य संयुगे विजयी स्वपुरीं यायातं तत्तु मे स्यादयस्करं शरैस्तु सङ्कुलां कृत्वा लङ्कां परबलार्धनः मान्नयेद्यदिं काकुत्सः सत्तस्य सदृशं भवेत् तस्य विक्रान्तमनुरूपं महात्मनः भवेदाहवसूरस्य तदा त्वमुपस्वादय
तदर्दोपहितं वाक्यं सहितं येतु संहितं निशम्य हनुमान् शेषं वाक्यमुत्तरमब्रवीत् देवि हर्युक्षसैन्यानामीश्वरप्लवतां वरां मीश्वरप्रवतां वरः सुग्रीवः सत्त्वसम्पन्नस्तवार्धे कृतनिश्चयः सवानरसहस्राणां कोटिभिरभिसंवृतः क्षिप्रमेष्यति वैदेहि राक्षसानां निबर्हणः तस्य विक्रमसम्पन्नाः सत्त्ववन्तो महाबलाः मनःसङ्कल्पसाम्पाता निदेशे हरयस्थिताः येषान्नो परिणादस्तान्न तिर्यक्सज्जते गतिः न च कर्मसु सीदन्ति महास्वमिततेजसः असकृत्यैर्महोत्साहैः ससागरधराधरां प्रदक्षिणीकृता भूमिर्वायुमार्गानुसारिभिः मद्विशिष्टाश्च तुल्याश्च सन्ति तत्र वनौकसः मत्तप्रत्यवरः कश्चिन् नास्ति सुग्रीवसन्निधौ अहं तावदिव प्राप्तः किं पुनस्ते महाबलाः न हि प्रकुष्टा प्रेष्यन्ते हीतरे जनाः तदलं हरितापेन देवि शोकोऽप्यपैतु ते एकोत्पातेन ते लङ्कामेष्यन्ति हरियूदपाः मम पृष्ठगतौ तौ च चन्द्रसूर्या विबोधितौ त्वत्सकाशं महासत्त्वौ नृसिंहावागमिष्यतः तौ हि वीरौ नरवरौ सहितौ रामलक्ष्मणौ आगम्य नगरीं लङ्कां सायकर्विदमिष्यतः सगणं रावणं हत्वा राघवो रघुनन्दनः त्वामादाय वरारोहे स्वपुरं प्रति यास्यसि तदा स्वसहि भद्रन्ते भवत्वं कालकाङ्क्षिणीं न चिराद्रक्षसे रामं प्रज्वलन्तमिवानलं निहते राक्षसेन्द्रेऽस्मिन् सपुत्रामात्यबान्धवे त्वं समेष्यसि रामेण शशाङ्केनेव रोहिणीं क्षिप्रं त्वं देवि शोकस्य पारं यास्यसि मैथिलीं रावणं चैव रामेण निहतं रक्षसे चिरात् एवमाश्वास्य वैदेहीं हनुमान् मारुतात्मजः गमनाय मतिं कृत्वा वैदेहीं पुनरब्रवीतु तमरिग्नं कृतात्मानं क्षिप्रं दक्ष्यसि राघवं लक्ष्मणं च धनुष्पाणिं लङ्काद्वारमुपस्थितं न कदंष्ट्रायुधान् वीरान् सिंहशार्दूलविक्रमान् वानरान् वानरेन्द्राभान् क्षिप्रं रक्षसि सङ्गतां शैलाम्बुदनिकाशानां लङ्कामलयसानुषु नज्जतां कविमुख्यानामार्ये यूदान्यनेकशः स तु मर्मणि घोरेण ताडितो मन्मदेषुणा न शर्म लभते रामः सिंहादित इव द्विपः मारुदो देवि शोकेन मा भूत्ते मनसो प्रियं शशीववत्या शक्रेण भर्त्रानादवितिह्यसि रामाद्विशिष्टः कोऽन्योऽस्ति कश्चित् सौमित्रिणा समः अग्निमारुतकल्पौ तौ भ्रातरौ तव संशयौ नास्मिन् चिरं वत्ससि नासिं शिरं वत्ससि देवि देशे रक्षोगणैरद्युषितेति रौद्रौ न चेतिरादागमनं प्रियस्य क्षमस्वमत्सङ्गमकालमात्रं नास्मिन् चिरं वस्यसि देवि देशे रक्षोगणैरद्युषितेति रौद्रे न ते चिरादागमनं प्रियस्य क्षमस्वमत्सङ्गमकालमात्रम् इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 39 सर्गः समाप्तः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमां हनुमन्यत्नमास्ताय दुःखक्षयकरो भव। यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च
న్యూనాని చాతిరిక్తాని క్షమస్వ పురుషోత్తమః. కాయేన వాచా మనసేంద్రియైర్వా బుద్ధ్యాత్మనా వా ప్రకృతే స్వభావాత్ కరోమి యద్యః సకలం పరస్మై నారాయణాయేతి సమర్పయామి. శ్రీమన్నారాయణాయేతి సమర్పయామి. సర్వం శ్రీకృష్ణార్పణమస్తు. శ్రీరఘునందన పరబ్రహ్మణే నమః. ఓం శాంతి శాంతి శాంతి.